देवयजन्ता साध्याभियन्ते तस्मात् यज्ञाकरुदः अजुस्सामान्यज्ञिरे छन्दागुं सज्जरे तस्मात् यजुस्तस्मात् जायत तस्मात् एकेजो अजातः गावोह यज्ञिरे तस्मात् जावयः यत्पुरुषं यदनुः तदिदाव्यकल्पयन् मुखं यमस्य तौ बाहु गावो रूपादा उच्यते ब्राह्मणो अस्यामुखमासीत् बाहुराजन्यस्वः पुरोदतस्य त्रयस्यः तत्स्यागं शूद्रजायत चन्द्रमा मनसो जातः चक्षो सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुर्जायत आव्याहासीदन्तरिक्षं शीर्षो ज्योत्स तच्छयो रावणीमहे गातुं यज्ञाय गातुं स्वस्तिरस्वनः स्वस्तिर्मानुषेभ्यः पूर्वञ्जिगादिवेषजं सन्नो अस्मदेवते शंसदुष्पदे ॐ शान्ति शान्ति शान्तिः साना बाबू सान ఇది నారాయణ ఉపనిషత్తు చదువుతున్నాను ఇది నీడు వేయండి सहनावतु सहनोपनत्तु सह वीर्यं करवावहै तेजस्विनामतीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ अद पुरुषो वै नारायणो कामयति प्रजा सृजयति नारायण प्राणो जायते मनः सर्वेन्द्रियाणि च कं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायण ब्रह्म जायते नारायण रुद्रो जायते नारायण इंद्रो जायते नारायण प्रजायन्ते नारायण पासिच्चा शुद्ध सर्वाणि छन्दांसि नारायण